ହ୍ୟାଲୋ ସାଙ୍ଗମାନେ, ଜୟ ଜଗନ୍ନାଥ। ମୁଁ ଶିବାନୀ welcome କରୁଛି ମୋର ଆଉ ଗୋଟେ ନ୍ୟୁ ବ୍ଲଗ୍ରେ। ତ ଆଜି ହେଉଛି ଆମ ଘରେ ପିତୃଶ୍ରାଦ୍ଧ, ତ ସେଥିପାଇଁ ଦେଖନ୍ତୁ ସବୁ ପ୍ରିପାରେସନ୍ ଚାଲିଛି। ଆଉ ଦେଖନ୍ତୁ କ'ଣ କେମିତି ହେଉଛି ଆଜି ପିତୃଶ୍ରାଦ୍ଧ। ଆଉ ବୋଉ ଏଇଠି ପୂଜା କରୁଛି। ଚାଲ, ବାବା କ'ଣ କରୁଛନ୍ତି? ବାବା ଏଠି ସଜାଡ଼ା ସଜାଡ଼ି କରୁଛନ୍ତି ସବୁ। ବ୍ରାହ୍ମଣ ଆସିବେ ଏବେ, ଦେଖ। त्राहिमं पुण्डरीकाख्य सर्पाप हरोहरि, सर्वकेश हरोहरि, सर्वदुःख हरोहरि। वटुधारण ओं वटमन्त्रस्य ब्रह्म ऋषिः गायत्री छन्दः, वटुरुचिं वटुकाय नमः। अथ शीतसंस्यां पद्वाक्यं पीतवाससं कदम्बमालिनं पुष्पं धायतं नास्ति दुर्गति। चन्दनधारण चन्दनं समः सत्यवताः प्रदीप प्रज्वलनं। ॐ दीपधाराय नमः। बोधीपदेवस्तं तमसाक्षिः यावत्तं समाप्ति तावत्तं सुस्थिरो भवः। हरि ओम्। नील तुलसीदल शुक्लपुष्पगन्धदलानि गृहीत्वा सङ्कल्पवाक्यम् उच्चरेत्। नमः श्री विष्णु गंगा सरस्वती नर्मदे सिंधु कावेरी जलस्मिन् सन्निधिं कुरु। कुरुक्षेत्र गया गंगा प्रभास पुष्करां च एतानि सुविधा। अस्मिन् संकल्पिते कर्मणि सिद्धिरस्तु। संकल्पितार्थ फलसिद्धि सन्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु। व्याकरी छन्दियो यदा कृते तदैवं तद् संकल्पमस्तु। वडा करो मंडल पूर्णपति रखते मघातिला प्रसन्तु सतावः पितॄन् हविषभवे नागस्पतस्य पितृकामः हरदास लोकनाथदास ग्रामोदाहरणं तस्य मातामह प्रमातामह वृद्धस्य मातामह प्रमातामह वृद्ध मातामहरं वैद्यनाथदास पुत्री सर्भं सदामः रामदास पुत्री सर्भं सदामः कृष्णदास पुत्री सर्भं सदामः रुचन संज्ञं सुदीवा पुत्री सुगन्धुरमः हरिहरदास लोकनाथदास रामदास पुत्री सुगन्धुरमः मातामह मातामह वृद्ध मातामह वैद्यनाथदास रामदास पुत्री पुत्री सुगन्धुरमः रुचन संज्ञं सुदीवा पुत्री सुपुष्पं सर्भं सदामः पितृपितामह प्रपितामहरं हरिहरदास लोकनाथदास दामोदरदास पुत्री सुपुष्पं पितृपत्रे सुदूपं सर्भं सदामः धूपादि मातामह पुत्री सुदूपं सर्भं सदामः धूपादि पुष्पं अतो दीपं सर्भं दीपो देखि देवपत्रे सुदीपं सर्भं सदामः दीपादि पुष्पं तवन्दमिद्धूतं हतः सर्वे सुरदानच्च सत्यं सत्यं स पिशाचसं। ओम ब्रह्मणे नमः, विष्णवे नमः, रुद्राय नमः, श्री नमः, श्री हुतासनाय नमो नमः। श्री सत्यलक्ष्मी स्वप्ना बहुरात्रे पार्श्वक्षत्राणि रूपमसवातं इष्टनिशानं मोहिशान सर्वलोकमहिशानं अस्ति तण्डुलानि गृहीत्वा धूरि संज्ञसदेवा रथ संज्ञसदेवा मधुरीसो तण्डुलं सदामः। एतभ्यो पीतरदास दास स पितृपुनः नागसुरस्य तस्य पीतः हरिहरदास पुत्री तण्डं सदामः। पितामह लोकनाथदास पुत्री तण्डं सदामः। दामोदरदास पुत्री तण्डं सदामः। नागसुरत्रस्य तस्य मातामह प्रमातामह वृद्ध प्रमातामहं वैद्यनाथदास पुत्री तण्डं सदामः। रामदास पुत्री तण्डं सदामः। विष्णुदास पुत्री तण्डं सदामः। पत्रोपुरी गन्धुरमः दूरसंज्ञसदेवा रत्नसंज्ञसदेवा पितृपितामह पितामहं हरिहरदास लोकनाथदास रामदासानं मातामह प्रमातामह वृद्धप्रमातामहं वैद्यनाथदास रामदास कृष्णदासानं पुत्रपितावाङ्गीसु हरिहरदास लोकनाथदास दामोदरदासानं मातामह प्रमातामह वृद्ध प्रमातामहं वासुदेव रत्नसंज्ञसदेवा पितृपितामह पितामहं हरिहरदास लोकनाथदास रामदासानं मातामह प्रमातामह वृद्ध प्रमातामहं वैद्यनाथदास रामदास कृष्णदासानं पुत्रपितावाङ्गीसु दुःखं रूपाधुपुष्पं दीप अरे। दूरसंज्ञसदेवा रत्नसंज्ञसदेवा रामदासानं मातामह प्रमातामह वृद्ध प्रमातामहं वैद्यनाथदास रामदास कृष्णदासानं पुत्रपितावाङ्गीसु स्वाहा नैवेद्यं प्रदातं सदां प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा ओम स्वाहाय स्वाहा। अन्ये प्रतिष्ठिता देव सर्वमन्न प्रतिष्ठितं तस्मात् प्रदानेन द्योताङ्गे जनार्दनः अत्र जोडामृतो बोध अग्रे मुखलक चालो देव्यान् पक्षी दूरसंज्ञसदेवा रत्नसंज्ञसदेवा पुत्रदेशो जोडामृतो नागसुरस्य तस्य पितृतास दामोदरदासानं पुत्रदेशो जोडामृतो तमः परमात्मः पुत्रपात्महनं वैद्यनाथदास रामदास जोडामृतो नमस्तु। अयं तु न पितर सौम्या स्वाग्निस्वाता पथिर्व देवदान्ये कृष्णाय नमो नमः। वसरतसरसज्ञ ऋतुपितनो सदा हेमन्ताय नमस्तुभ्यं नमस्ते शिशिराय च। मधु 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 मधुमाता ऋतायते सिन्धवः माधिन्नौ सन्तोषदिः मदं कुं ससो मधुमत्पाथिवर्गः मधुधरः पीता मधुमन्नवस्पन्दाः क्रियते जयाग्निर्दास्तापै भूदत्तेन चन्नेन तृप्तं जान्तुम्। एतभ्यो पीतरदास दासस्य सदामः लिपवादस्मै सदामः कुशाग्रे उदकं नमः। एतभ्यो पीतरदास दासस्य पितृणः नागसुरस्य तस्य पितामह लोकनाथदास। एतभ्यो पीतरदास दासस्य पितृणः नागमः कुशाग्रे उदकं नमः। एतभ्यो पीतरदास दासस्य पितृणः नागसुरस्य लेपवागस्मै सदामः कुशाग्रे उदकं नमः। एतभ्यो पीतरदास सदामः लेपवागस्मै सदामः कुशाग्रे उदकं नमः। एतभ्यो पीतरदास दाउदकं नमः। भारतजननाथे सोवस्त्रं सदामः अधुपिण्डुपि गन्धुर्मः विकिन्न पिण्डुपि गन्धुर्मः पितामह प्रपितामहनं हरिहरदास लोकनाथदास दामोदरदासनं मातामह परमात्मः वृद्ध परमात्महनं वैद्यनाथदास रामदास कृष्णदासनं कृष्णदासनं पकड़े इंदु यथा अमृत नैवेद्यं स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा दानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा कर्मकार्य नमः नैवेद्यन्ते पिण्डोपरि जलधारं दद्यात्। নিয়ে আছি। सोमाय पितृमते नमः इति प्रतिपिण्डं नमस्कृत्यं देवताभ्यो पितृभ्यश्च सोमाय पितृमते रक्षितपिण्डतोसराय। हरि ओम्। पिण्डपत्रे स्थापयित्वा ऊर्ध्वं पिण्डं गृहीत्वा पिण्डपत्रे स्थापयित्वा ऊर्ध्वं पिण्डं गृहीत्वा पिण्डपत्रे स्थापयित्वा ततो सर्वो गृहीत्वा पिण्डपत्रे स्थापयित्वा नमो पितृपितामहाय प्रपितामहाय वसुरूपाय रुद्ररूपाय आदित्यरूपाय। କ୍ଷୀର ଅଣାଇ ଚିକଣ କ୍ଷୀର ମାନେ ଯେପଟୁ ଅପରପଦ ସାତ ଆରମ୍ଭ ହେଲା। ଚକ୍ରବାକ ଦୀପ ହଂସର ସୀମାନ ସ୍ଥିତି ଅପି ଜାତା କୁରୁକ୍ଷେତ୍ର ଓମ୍ ଗୋଟେ କୁରୁକ୍ଷେତ୍ର ବ୍ରାହ୍ମଣ ବେଦ ପାର୍ଗାः ପ୍ରତ୍ୟୁତ ଦୁର୍ମାଦ୍ୱାରं स्वयं तभ्योऽवशिवत देवताभ्य पितृभश्च महाजुगवचनः स्वाहाय स्वाधाय नित्यं नमो नमः। ମନେ ଗୁରୁପାପାତ ଗୋଦାନପାତକାत् ପିତୃ ଏ ପିଠରେ ଏ ବଡ଼ ତାକୁ ଟିକେ ଖାଲି ଖାଲି ପିଣ୍ଡ ରଖ ଦେଇ ତାଙ୍କ ହାତ ବଡ଼। तस्य पितृपितामह प्रपितामहं नागसुगत्रस्य हरिहरदास लोकनाथदास दामोदरदासं स्वस्ताङ्गत्सः ଏହି ସୂର୍ଯ୍ୟ ସହସ୍ରାଂଶ ତେଜରାଶୁ ଜଗତ୍ପତ୍ତାं କମ୍ପାୟମଂ ଏହି ସୂର୍ଯ୍ୟ ସହସ୍ରାଂଶ ତେଜରାଶୁ ଜଗତ୍ପତ୍ତେ ଅନୁକମ୍ପାୟମଂ ମୁକ୍ତା ଗୃହ ଦିବାକରः। विष्णोर्देहित्यादि पूर्वकतः विधिविष्णुविशिष्टायां पुण्यायां सुकृतोः नमः। विष्णोर्विष्णुर्विष्णुः साति पुरुषोत्तमजं शङ्करामि शरणं हरिं शङ्करचक्रगदापाणि दर्कन्याच्युतो गोविन्दपुण्डरीकाख्यस्य नमस्ते विष्णोर्विष्णुर्विष्णुः। अद्य एव सर्वं प्रतिष्ठितं तस्मात् प्रदानेन व्यर्थं जनार्दनः कुशलं विमोचनं पवित्रवन्तं गजिन्नमन्तं नन्यागृतं समिकृतं तै स्मृते सकल्याणं भाजं तत्र जाति पुरुषोत्तमजं शङ्करामि शरणं हरिं शङ्करचक्रगदापाणि धनुरासनं शिवदासनं सविवाराय तस्य ज्येष्ठभ्रातः पितामहं ब्रह्मं सम्प्रदाय प्रतिष्ठिता देवसर्वं प्रतिष्ठितं तस्मात् प्रदानेन व्यर्थं जनार्दनः कुशग्रन्थितु विमोचनं पवित्रवन्तं गजिन्नमन्तं वेदान्तवेदं कृतानं आयुषमग्रं प्रतिमुञ्च शुभ्रं कुशग्रन्थितु विमोचनं कुशग्रन्थितु विसर्जनं। ते ब्रह्मप्रमार्गप्रमार्गस्तु वेदकं तस्य सर्वमतः पूर्णमिदं पुनः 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 भावसतेन ब्रह्मदेवाय गुणं कातरवत्ताय गोविन्दाय सर्वं नमस्ते। ଦେଖ, ବୋଉ ଏବେ ରୋଷେଇ କରୁଛି। ବୋଉ, କ'ଣ କ'ଣ ହେଇଗଲାଣି? ଭାତ ହେଲା, ଡାଲି ହେଲା, କ୍ଷୀରି ହେଲା। ଆଉ କ'ଣ ହବ? ଆଉ ତରକାରୀ ହବ, ଖଟା ହବ, ଭଜା ହବ। ଦେଖ, ମାଟି ହାଣ୍ଡି କ୍ଷୀରି, ସେପଟେ ଡାଲି ଆଉ ସିଆଡ଼େ ଭାତ ଅଛି ଦେଖ।